राम सर्वेभ्यः स्वागतम्। गुरुरेव गतिः गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे, न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा, कुर्वे सेवाञ्च कायेन वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योम्नि ह्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। नमस्सभायै सभापतिभ्यश्च पुनः स्वागतं व्याहरामि। सर्वेभ्यः सर्वाभ्यश्च मुख्य शिक्षिकायाः च शोभा वासुकी महोदयायाः अपि स्वागतं व्याहरामि। इदानीं आङ्ग्लभाषया वक्ष्ये। Just an introduction about the teacher of the course. We all know she is our favorite and popular teacher, Shobha ma'am. A small introduction about ma'am. So, Shobha ma'am is a Vidya Varadhi. She's a doctor, PhD from Rashtriya Sanskrit Samsthan. She's, of course, very well known for her oratory skills. We have all seen her classes. We have all attended her classes for a very long period of time. We've been there for the three courses which ma'am has conducted from Vyoma, which is Subhashita Nidhi, Madhyama Vyayoga, and Malavikagnimitram. So, her experience of 15 plus years of teaching school children and adults and various other age groups is a very, very huge benefit for all of us. We are very lucky to be under her and learn this wonderful course from her. Ma'am has set up Trayi Samskrita Kendra. It is a weekly meet train for young kids for storytelling and drama in Sanskrit. Of course, she was a teacher who has also conducted various classes for Sambhashanam, for spoken Sanskrit, for many other kavyas and other lipis in Samskrita. So we are very, very honored to have you, ma'am, here. Thank you so much for being here. Thank you so much for having this course here. Now I would request my Vishwanath sir to speak a few words about it. Ram Ram Ram. Nath samarambham nathayamuna madhyamam asmadacharya padyantam vande guru paramparam Shriman Venkatanathāryah Kavitarkika Kesari Vedantacharya Vargyo me Sannidhattam Sada Hridi. Sarvebhyah Namaskaraha. Ram Ram Ram. Kechana Upanyaseshu अस्माकं ज्येष्ठाः भाष्यकाराः उपन्यासकाराः वदन्ति नम्म पेरुमाळ् यद्यपि पेरुमाळ् बहवः सन्ति अष्टोत्तरशत दिव्यदेशाः सन्ति परं नम्म पेरुमाळ् इति यदा वदामः तर्हि श्रीरङ्गमेव वदामः इति ते भक्त्या वदन्ति एव तथैव आಳ್वार्स् वयं जानीमः बहवः सन्ति आಳ್वार् सन्तः ये वैष्णव सन्तः सन्ति बहवः सन्ति नम्माಳ್वार्तः प्रारभ्य वयं पश्यामश्चेत् अद्यतन सन्तपर्यन्तं बहवः सन्ति परं नम्म आಳ್वार् इति वदामश्चेत् षडगोपन् स्वामिनः एव भविष्यति तथैव यदि वयं देशिकन् इति वदामश्चेत् यद्यपि सर्वे आचार्याः गुरवः देशिकशब्देन वक्तुं समर्थाः अर्हाः योग्याः एव तथापि इदं देशिकन् पन्न ग्रन्थम् इति यः कोऽपि वदति चेत् तत्र कं द्योतयति उद्दिशति इति वयं पश्यामश्चेत् श्री वेदान्त देशिक महोदयान् स्वामिनः एव ते तत्र द्योतयन्ति वदन्ति तादृश विशेष गौरवं वर्तते वेदान्त देशिक महास्वामिनः
एवमेव तत्र पश्यामश्चेत् कथं तेषाम् आविर्भवः इति तत्र विशेषकथा वर्तते। भगिनी एव वदति अग्रे तेषां किञ्चित् किञ्चित् तेषां जन्मचरितं तत्र उपाख्यानानि यानि सन्ति अवश्यं मध्ये मध्ये वदति। परं केवलं तत्र तिरुपतौ यदा अनन्तसूरि महाभागाः तेषां पितृपादाः यदा तत्र गच्छन्ति यात्रार्थं तत्र घण्टा अनुग्रहं भविष्यति, तस्य विस्तारकथा भगिनी वदति। तेन तेषां प्रादुर्भवः आविर्भवः जातः तादृश घण्टा अनुग्रहेण। तदर्थमेव अद्यापि तत्र प्रत्येक घण्टा सेवा नास्ति, केवलं घण्टानादः यत् उपरि तत्र बध्नीतः वर्तते तेनैव घण्टानादं सायङ्काले भविष्यति। एवं तेषां विशेष प्रादुर्भावः अवतारः एव इति अस्माभिः वक्तुं शक्यते। तत्रापि वयं पश्यामश्चेत् बहवः दृष्टान्ताः सन्ति तेषां जीवनकथायां। पञ्चवर्षे एव काञ्चीपुरं गच्छन्ति पित्रा सह, तत्र आचार्याः उपन्यासं कुर्वन्तः भविष्यन्ति रामानुजस्य श्रीभाष्यम् अधिकृत्य। यदा ते तत्र गच्छन्ति तत्र आचार्याः अतीव सन्तुष्टाः भूत्वा स्थगयन्ति उपन्यासम् एकनिमेषम् आशीर्वादं कर्तुं। तदा आशीर्वादं सर्वं समाप्यते, ते नमस्कारं कुर्वन्ति, अनन्तरं ते गन्तुकामाः भविष्यन्ति। तदा अग्रे किमुक्तं मया, कुत्र मया स्थगितम् इति ते न जानन्ति। तदा देशिकाः, पञ्चवर्षीयाः देशिकाः स्मारयन्ति, अत्रैव भवता स्थगितम्, अग्रे कृपया वदन्तु इति। तादृश पञ्चवर्षे एव तादृश अपार ज्ञानं प्रतिभा च आसीत् तेषां। सप्तवर्षे उपनयनम्, अनन्तरं वेदशास्त्राणाम् अध्ययनं, तदनन्तरं तेषां तत्र विवाहः, विवाहानन्तरं गार्हस्थ्य धर्मे उञ्चवृत्ति, उञ्चकणशः आदाने वयं सर्वे जानीमः उञ्चवृत्ति इत्युक्ते किमिति। तादृश उञ्चवृत्त्या ते स्वजीवनं यापितवन्तः। ततः प्रवृत्ति तत्र बहूनां ग्रन्थानां रचना अभूत्, स्तोत्रग्रन्थानां, व्याख्यानग्रन्थानां, नाटकमपि आसीत्। तत्र संकल्पसूर्योदयः इति तत्र नाटकस्यापि नाम। ग्रन्थाः सन्ति, तमिळ् प्रबन्धानि सन्ति, एवं बहवः ग्रन्थाः रचिताः तैः। तदनन्तरं तिरुवहीन्द्रपुरं तत्र गत्वा प्रत्यक्ष गरुड स्वामिनः अनुग्रहः गरुडमन्त्रोच्चारणेन, अनन्तरं गरुडेन प्रेरितः हयग्रीव मन्त्रोच्चारणेन हयग्रीवस्य प्रसादः, स एव विग्रहः इदानीमपि तत्र वर्तते। एवं तत्र विशेषघटनाः घटिताः। तदनन्तरं काञ्चीपुरं, श्रीरङ्गम् एतादृश क्षेत्रेषु एव उषित्वा तेषां जीवनम् अतीव लोकक्षेमाय पूर्णमेव अभूदिति वक्तुम् अस्माभिः शक्यते। एतादृश महानुभावाः तैः रचितग्रन्थेषु तत्र शिखरप्रायं, रत्नप्रायं, भक्तिपूर्वकं, भक्तिप्रबोधकं, रामभक्तिप्रबोधकम् इति वयं वदामश्चेत् तत्र रघुवीरगद्यमेव। तत्र इदानीं जनाः वदन्ति लीडर्शिप् क्वालिटीस् इत्यादि सर्वं वदन्ति। वयं महावीर वैभवम् आख्य रघुवीरगद्यं पश्यामश्चेत् तत्र अस्माभिः तत् यदा वयं वदामः तदा अस्माभिः कल्पना कर्तुं शक्यते। यू कैन सी अ ग्रेट लीडर हू इज वॉकिंग एंड कमिंग when you actually chant that रघुवीर गद्यं, तादृश अनुभवः भविष्यति। तत्र केवल अस्माकं वृन्दा भगिन्याः कक्ष्यां ये तत्र भागं स्वीकृतवन्तः ते सर्वेपि उक्तवन्तः इदानीं तु तत्र अर्थमपि ज्ञात्वा, तत्रापि सरल संस्कृतेन अर्थं ज्ञात्वा यदा वयम् इतोपि श्रद्धया वयं प्रतिदिनं मन्त्रवत् भविष्यति। रघुवीर गद्यम् इस् नाट् अ ऑर्डिनरी श्लोक, इट् इस् अ मन्त्र। तत् केवलं यदा वयं प्रतिनित्यं तस्य अनुवर्तिं कुर्मः तदा एव अस्माभिः अनुभवं कर्तुं शक्यते। तत्रापि विशेषतया अस्माकं मातृरूपा अस्ति शोभा भगिनी। I think all of us know the मातृवात्सल्यं with which she brings it, and her statement till date, the one statement which I will never forget, अस्माभिः तत्र सर्वदा, and which I try to inculcate even in our conversations or in our lectures or in our ways of discussions or way of spreading Sanskritam is जनाः यदा संस्कृतम् इति चिन्तयन्ति भीतिः मास्तु प्रीतिः अस्तु. This is her life motto. The way she does it with that preeti is there in her heart, in her vachamsi, in her smile,
in her teaching, sarvatrapi bhavishyati. Though she can speak in the most shastric terms of advanced Sanskritam, tathapi sa kim karoti ativa saralataya. Saralavakyani rachayitva yena yaihi asmabihi sadharana janairapi avagantum shakyate. Even a starting beginner can attend these classes. And then our confidence will come because of the Purva Samskara, because of our Prantiya Bhashayaha Samskara also. We already know X amount of X proportion of Sanskritam. Tadupari yada matravatsaleena sa saralataya bhavukataya sa yada varnayati asmabihi pathayati tada avashyam arthavagamanam bhavishyateva chintaya mastu. Tatra ante kinchit Angla bhashya anuvadam karotu kinchit vadatu tatsarvam mastu. यथा सा पाठयति सा अनुवर्तयति अनुवदति तथैव आनंदेन अनुभवन्तु रामभक्तिं वर्धयन्तु इति वयं सर्वे प्रार्थयामः पौनः पुण्येन साष्टांग नमस्कार पूर्वकं तस्यै स्वागतं व्याहरामि we are going to get one more treat by Bhagini. Each of her courses, Subhashitani or Malavikaagnimitram, has been very well appreciated by people. Tadrisha Sarala Samskrita, it is rare gem. First of all, to get classes in pure Sanskritam is a rarity. And that Sanskritam, when it is done in a simple manner, Saralataya yada asmabi bodhitam bhavati, tada it is a very, very rare thing. And these are the kind of classes as beginners, all of us should attend. Asmabi avashyam tatra prati kakshya api ativa shraddhaya asmabi bhagam svikritya agantavya anantaram anandena anubhutavyam api iti asmabi prarthyate. Punaha swagatam vyaharami agatebhyah sarvebhyah chhatrebhyah पोष ये तत्र ज्येष्ठाः सन्ति ज्येष्ठेभ्यः सर्वेभ्यः अपि पौनः पुण्येन व्योमा लिंग्विस्टिक लैब्स फाउंडेशन द्वारा स्वागतं व्याहृत्य अग्रिम ये नियमाः सन्ति ये कथं अत्र कक्षायां अस्माभिः प्रवेशः कर्तव्यः कथं परीक्षाः भविष्यन्ति तत्सर्वम् औपचारिकविषयाः सर्वं लक्ष्मण अनुजः वदति तस्मै दीयते राम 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 स्वागतम् धन्यवादाः अग्रज अहोभाग्यम् अस्माभिः इदानीं वयं द्रक्ष्यामः किं कर्तव्यं कक्ष्यार्थम् इति. Now let us see what all we need to do for joining this class. All of you would have already known all of these, but still just to reiterate these things, I will be telling you how to join the class. So first, to join the class, we need to log into the website www.sanskritfromhome.org. This is our new website. All of you know. Now all of you would be using this website. Log in with the credentials which you have given. You would have already registered to our website. So please log in with the exact credentials which you have given. All of you would have taken this course because of which you are able to join this. If you have not, please click on the enroll button in the course. Once you log in, you will directly go to the student dashboard. There in today's classes section, you can find the link to join. Once the teacher starts the webinar, you can join. This is the join now button, which is here. I will also show you exactly how it looks on the website. So this will be the student dashboard. As soon as you log in, you will be able to see this. Now, right here, Raghuvira Gadyam of Sri Vedanta Deshika. This class has started. So the teacher has started the class. Now, if you click here, you will directly go to the class. You will directly come to the Zoom webinar and you will to attend the class. Now, what do we need to do is, the first thing is, during the webinar, a day before the webinar, that is 24 hours before the webinar. So the webinar is starting at 6:30 p.m. on Mondays and Wednesdays. You will get a reminder 24 hours before, and you will get a reminder 1 hour before the webinar. And also when the webinar starts, you will get a reminder as to classes started. We do not want any one of you to miss any of these classes. So please look at these. Please mind that none of these emails will have the link to join the class. You will have to join the class from the website itself. Just now, the way I showed,
with the help of this join now button, you need to join the class. You can join from your PC, from your Android device, or any of your iOS devices. It is very much recommended for all of you to use headphones with mic. There might be some interactions which you will have to do with the teacher. So it is very, very recommended for all of you to please have the headphones with the mic so that none of your questions are missed, your queries are missed. And if you have any doubts, there are two sections. One, you can raise the hand, and then you can put your question in the Q&A section. So please use these only if necessary. Only if you have genuine doubts. All the doubts will be solved by the teacher during the webinar as per her convenience. So please do wait for the doubts to be solved. And of course, these webinars are recorded and they shall be uploaded in the course page. So again, you will be able to access the content with the course which you have taken. You will find the content in the dashboard itself. You can also go to this course page link which has been given. There, even there, you can access the materials and you will be directed to your dashboard. Please close all the other apps which use internet in your browser, in your PC, and in your laptop or in your phone when you are using. You should make sure that none of the other this class of yours. So please close other apps so that the internet is completely focused on this. For any doubts or queries, please feel free to write to ma'am at shobha.vyoma@gmail.com or also from at sanskritfromhome@vyomalabs.in. Please feel free to contact us if you have any more doubts or queries. These sessions will also be uploaded on YouTube. So in case you have missed any session, you will be able to go back. So these two are the same. The video link will be there in the website and also on YouTube. Please make a lot of use of it for revision purposes and all the other purposes. You will have the video, audio, and presentations available for each class. So thank you so much. If you have any doubts, as I told, please feel free to contact us. Feel free to put a mail to us. Thank you so much. Ram Ram Ram. Hope I have not taken a lot of time. I request Mahodaya to start her class. कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्री गुरुभ्यो नमः। वंदे संस्कृत मातरम्। शुभ सायम्। श्री रघुवीर गद्यम् इति अस्य कार्यागारस्य सर्वेभ्यः सहृदय श्रोतृभ्यः मम हृत्पूर्वक प्रणामाः। यथा पूर्वम् एषा कार्यशाला अपि निर्विघ्नतया यशस्विनी भवतु इति विघ्नेश्वरं सम्प्रार्थ्य आरम्भं करोमि। संस्कृत भाषायाम् एकं सुभाषितम् अस्ति। अमन्त्रम् अक्षरं नास्ति नास्ति मूलमनौषधम् अयोग्यः पुरुषो नास्ति योजकः तत्र दुर्लभः योजकस्तत्र दुर्लभः इति सुभाषितम् अस्ति। अस्य सुभाषितस्य सारः चतुर्थपादे अस्ति। योजकः तत्र दुर्लभः इति। तादृशेषु दुर्लभेषु योजकेषु अन्यतमः व्योमगणः, व्योमसंस्थायाः गणः। अतः सा संस्था अहर्निशं संस्कृतस्य संस्कृतेः संस्कारस्य संवर्धनाय समाजमुखी कार्याणि प्रायः भवन्तः सर्वे जानन्ति एव एतादृशानि कार्याणि कुर्वती अस्ति। एतादृश सुवर्णावसरं
मह्यं दत्तवद्भ्यः व्योमबन्धुभ्यः मम प्रणामाः। गत प्रायः 10 दिनात् पूर्वं विजयदशमी उत्सवः सम्पन्नः। अस्य वर्षस्य अन्ते अपि एका विजयदशमी अस्ति। का सा? प्रायः भवन्तः जानन्ति, सा व्योमसंस्थायाः विजयदशमी, दशमानोत्सवस्य समारम्भः। उत्सवस्य आरम्भे नान्दी इति एकः विधिः भवति। प्रायः श्री वेदान्तदेशिकस्य आदिकाव्यं रामायणं, तस्य आधारितकृतेः एषः कार्यागारः नान्दीरूपेण, दशमानोत्सवस्य नान्दीरूपेण प्रायः अस्ति इति अहं मन्ये। तथैव भवतु इत्यपि मम आशयः। अनन्तरम् अध्ययनार्थं एषः ग्रन्थः अथवा एतदेव गद्यं किमर्थं स्वीकृतम् इति तत्र कारणानि वक्तुम् इच्छामि। यतः प्रायः भवतां मनसि अपि अस्ति इति मन्ये। प्रथमं तावत् श्री रघुवीरगद्यम् इति एतस्य पठनाभ्यासः अस्य वर्षस्य युगादि समये श्रीमती बृन्दया कार्यागारः कृतः। तत्र पदानां उच्चारणक्रमः, पदविभागः, अल्पप्राण महाप्राणविषये ज्ञानं, कथम् एकैकस्याः चूर्णिकायाः पठनं, तत्सर्वं तया पाठितम्। सामान्यतः पठनस्य 4 सोपानानि भवन्ति, सोपानानि स्टेप्स्। प्रथमं किं? श्रवणं भवति। 10 विधभक्तिषु श्रवणमेव प्रथमं। श्रवणं, कीर्तनम्, अनन्तरम् एवमेव अग्रे गच्छति। अतः प्रायः ये रघुवीरगद्यस्य कार्यागारम् अत्र आगतवन्तः, भवद्भिः श्रवणसंस्कारः जातः अस्ति। द्वितीयं किं? यद् श्रूयते तस्य मुखेन वचनं, कथनं, वचनम् एवं। कण्ठपाठः कृतः सर्वैः, तदपि 5 वर्षस्य बालादारभ्य 80 वर्षपर्यन्तं तत्र भागं स्वीकृतवन्तः जनाः, बालाः, वृद्धाः, मध्यवयस्काः सर्वे। अतः श्रुतं भवता तत् पुनः भवद्भिः उक्तमपि। तृतीयं किं? पठनं। पठनम् इत्युक्ते अध्ययनम्। अस्मिन् कार्यागारे श्री रघुवीरगद्यस्य प्रतिपदार्थः सरलभाषया, तत्र धातूनां परिचयः वा, व्याकरणनियमाः, व्युत्पत्तिः, तत्सर्वं न भवति। एकैकस्य पदस्य सरल अर्थः संस्कृतभाषया, अनन्तरं भावार्थः, एकैका चूर्णिका, तस्य भावार्थं किं, तात्पर्य, सारः कः इति तत् पाठ्यते। एतेन किं भवति? तृतीयसोपानं। चतुर्थसोपानं लेखनं। लेखनम् इत्युक्ते कुत्र लेखनम्? अस्माकं यद् अधीतम् अस्माभिः तस्य पुनः मननेन चित्तपटले तस्य लेखनं भवति। तदा अध्ययनं सम्पूर्णं भवति। आचार्यात् पादमादत्ते इति सुभाषितम् अस्ति। मया यद् अत्र पाठ्यते तत् केवलं 1/4 of this circle, एकपादः मया पाठ्यते। भवतां मेधाशक्त्यनुगुणं कालक्रमेण सहपाठिभिः सोत्साहेन चर्चां कृत्वा एतस्य अध्ययनस्य सम्पूर्ण फलं लभ्यते। द्वितीयकारणं महावीरस्य गद्यम् एतत्। महावीरः कः? श्रीरामः। रामनाम्नः महिमम् अहं किं वदामि? सर्वत्र बहुभिः एतस्य विषये बहु ग्रन्थाः, संगीत त्यागराज महोदयैः कीर्तनानि रचितानि, दासवरेण्यैः गीतानि रचितानि। इदमिदानीं वाल्मीकिजयन्तिः 20तमे दिनाङ्के महर्षि वाल्मीकिजयन्तिः सम्पन्नः। वाल्मीकिः पूर्वं
रत्नाकरः इति दस्युः आसीत्। सः सर्वान् लुण्टाकः सर्वान् मार्गे पथिकान् बहु कष्टं दत्वा सः तान् तेषां धनं सर्वम् अपहरति स्म। तादृशः नारद महर्षिणा उपदिष्टः अथवा दीक्षितः रामनाम जपेन अनन्तरं वाल्मीकिः जातः। वाल्मीकिः भूत्वा अनन्तरं तस्य रामायण प्रसंगे आगच्छति। तस्य शोकः क्रौञ्च वियोगात् शोकः तस्य मनसि यः आसीत् स एव श्लोकत्वम् आगतः। शोकः श्लोकत्वम् आगतः इति तस्य वाक्यं, तत्र वाक्यमस्ति, कारणमस्ति रामायणस्य रचनायाः। 24 इत्येव एतस्याः प्रसिद्धिः रामायणस्य। यदा गीता इति पदं वदामः तेन पदेन भगवद्गीतायाः निर्देशः भवति। तथैव नाम जप इति अथवा नाम जप इति यदा वदामः रामनाम जपस्य विषये एव सा प्रसिद्धिः। तारकमन्त्र इत्यपि भवतारकमन्त्र इत्यपि रामनाम्नः प्रसिद्धिः अस्ति। नाम रामायण अधिकृत्य बहवः ग्रन्थाः रचिताः बहुभिः। रामायणकालात् अनन्तरं वयं जानीमः, तद् वदामि अनन्तरं कः किं ग्रन्थं रचितवान् इति। अनन्तरं विष्णुसहस्रनाम्नः अन्ते अपि पार्वती पृच्छति, कलियुगे जनाः कथं तेषां समयः नास्ति, सहिष्णुता अपि क्षीणा जाता अस्ति, तेषामपि उपयोगाय किं पृच्छति सा, केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पंडितैः नित्यं श्रोतुमिच्छामि अहं प्रभो। सापि पृच्छति, अहं लघु उपायं किञ्चित् वयं सर्वे इन् नट् शेल् इति इन्स्टेण्ट् एज् एतत् सर्वम् आहारविषये वा भवतु यत्किमपि भवतु जनानां सहिष्णुता क्षीयमाणा अस्ति। अतः स पृच्छति, एतस्य लघु उपायं सूचयतु इति परमेश्वरं पृच्छति। सः किं वदति, श्रीराम राम रामेति रमे रामे मनोरमे। सः श्लोकः अत्यन्त सुपरिचितः। अत्र राम इति पदस्य कटपयादिसूत्रम् इति संस्कृतभाषायां बहुत्र सङ्गीतशास्त्रे उपयुज्यते। बहु संख्या नियमाः तत्र उच्यन्ते। र इति अक्षरस्य संख्याद्वयं र इति र इति अक्षरं संख्याद्वयं सूचयति। म इति अक्षरं 5 इति संख्यां सूचयति। एतयोः गुणनेन मल्टिप्लै राम 2 into 5 संख्यानां वामतो गतिः इत्यपि अस्ति। यूजुअली द numbers once we have done with this process, they are read from the left to right. तथापि अत्र राम इति पदस्य 10 इति संख्या आगच्छति। राम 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 त्रिवारं यदा राम नाम वदामः 10 into 10 into 10 तत् सहस्रं भवति। एषा अन्यस्य कस्यापि नाम्नः न भवति। तद् एकः विशेषः। भवन्तः पश्यन्तु, यदि इच्छन्ति अन्य नाम लिखित्वा तस्य कटपयादिसूत्रं योजयित्वा 10 इति आगच्छति वा, त्रिवारं वदामः चेत् सहस्रम् आगच्छति वा इति। स एव विशेषः। राम इति पदस्य आनन्दः इत्यपि अर्थः अस्ति। आनन्दः सन्तोषः न, आनन्दः इत्युक्ते ब्लिस्। एतत् कदापि इट् नेवर् गेट्स् अफेक्टेड् बै एनी एक्स्टर्नल् फैक्टर्स्। तादृश नाम वसिष्ठ महर्षिणा दशरथ ज्येष्ठपुत्राय राम, यः आत्मा रामः अन्यानपि रमते स्वयमपि रमते, तादृश नाम दत्तं। नाम्नः सार्थकतां वयं तु पश्यामः एव रामायणे। तादृशस्य रामनाम्नः तस्य गुणविशेषाणाम् अध्ययनम् अथवा अनुभवः रसास्वादः अस्माभिः क्रियते। पिबरे रामरसं रसने इति सदाशिव ब्रह्मेन्द्राः वदन्ति। रसने जिह्वामुद्दिश्य वदति रामरसं पिब इति। वयमपि रामरसस्य आस्वादनं कुर्मः।
अनन्तरं तृतीयकारणं किम् इत्युक्ते प्रायः संस्कृतम् इत्युक्ते वाल्मीकिः तु रामायणेन आदिकविः, आदिकाव्यं रामायणं तेन परिचितः। अनन्तरं व्यासमहर्षिः महाभारतं पुराणानि एतेन प्रायः ये संस्कृतविषये किञ्चिदपि न जानन्ति तेषामपि एतत् ज्ञानम् अस्ति। अनन्तरं कालिदासः, संस्कृतम् इत्युक्ते पुनः झटिति यदा गीता भगवद्गीता भवति तथा संस्कृतम् इत्युक्ते नाटकं, तत्रापि कालिदासः इति तस्य विषये अपि जानन्ति। कति कृतयः, कति कवयः बहु लुप्ताः, केचन प्राप्ताः, एवमस्ति। एतादृश श्रेष्ठकविषु वेङ्कटनाथः, तस्य प्रशस्तिः कवि वदामि, तद् अनन्तरं तस्य वेङ्कटनाथः इति कविः, सः परशतं ग्रन्थान् रचितवान्। तस्य कृतेः परिचयः, आरम्भः तु कृतः एव श्रीरघुवीरगद्यस्य पठन अभ्यासद्वारा, कार्यागारद्वारा सः कृतः। इदानीम् अर्थावगमनेन किं भवति, भवतां मनसि यदा एकैका चूर्णिका यदा उच्यते तदा साक्षात् तस्य अर्थः यदा मनसि स्पष्टं भवति, तदा यदि तत्र संशयः अस्ति, प्रथमम् एतद् वक्तव्यं वा अनन्तरं वक्तव्यं वा, तत् क्रमेण कथं कथा, सम्पूर्णरामायणकथा कथं 94 चूर्णिकासु, 94 तत्र आरम्भे श्लोकः अस्ति, अन्ते अपि श्लोकः अस्ति, सम्बोधन, दे आर् आल् epithets, they are referring to, they are addressing to Rama with adjectives. तस्य यदा क्रमशः परिचयः भवति, कथायाः स्पष्टता भवति, चूर्णिकायां कापि जटिलता अस्ति, क्लेशः अस्ति चेत् तदपि अपगच्छति। यतः अर्थः यदा स्पष्टं भवति तदा पदस्य एकैकस्य पदस्य कदाचित् दीर्घा चूर्णिका भवति, तत्रापि क्लेशः अपगच्छति। अनन्तरं चतुर्थकारणं किम् इत्युक्ते संस्कृतभाषायाः वैशिष्ट्यकथनम्। अत्र एकं पद्यं वक्तुम् इच्छामि। वने चरामः वसुचाहरामः नदीस्तरामः न भयं स्मरामः इतीरयन्तोऽपि वने किराताः मुक्तिं गता रामपदानुषङ्गात्। पुनः मन्दं मन्दं वदामि। वने चरामः वसु च आहरामः, वसु चाहरामः नदीः तरामः, नदीस्तरामः न भयं स्मरामः इति ईरयन्तः, इतीरयन्तो वने किराताः मुक्तिं गता रामपदानुषङ्गात् इति पद्यमेकम् अस्ति। कः रचितवान्, कः लिखितवान् तस्य एतद् न ज्ञायते, अस्तु चिन्ता नास्ति, पद्यं तु अस्ति। किं तत्र प्रथम द्वितीयपादे चरामः आहरामः तरामः स्मरामः इति 4 क्रियापदानि सन्ति। प्रायः अत्र ये श्रोतारः सन्ति सर्वेषां संस्कृतभाषायाः सरलपरिचयः, प्राथमिकस्तरस्य परिचयः, केचन अग्रे बहु व्याकरण निष्णाता, व्याकरणशास्त्रे निष्णाताः अपि सन्ति, तथापि प्रारम्भिकस्तरे ये सन्ति तेषामपि पठामि पठावः पठामः, एवं स्मरामि स्मरावः स्मरामः, आहरामि आहरावः आहरामः, तरामि तरावः तरामः, स्मरामि स्मरावः स्मरामः। एवं उत्तमपुरुष यदा वयं कुर्मः तस्य बहुवचनरूपस्य परिचयः अस्ति। अत्र कथम् तत्र चतुर्थपादः किं वदति, मुक्तिं गता रामपदानुषङ्गात्। ईरयन्तः, ईरयन्तः इत्युक्ते उच्चारयन्तः। वने किराताः, वने किराताः व्याधाः अथवा निषधाः ये वने वसन्ति
ते दैनन्दिन तेषां दिनचर्या आसीत्। किं कुर्वन्ति ते? प्रातः उत्तिष्ठन्ति, किं ते प्रार्थनां स्तोत्रं वदन्ति, पूजां कुर्वन्ति वा? तेषां समयः नास्ति। ते किं कुर्वन्ति? वने चरामः, अटन्ति, वने सर्वत्र भ्रमणं कुर्वन्ति, वने चरामः। वसु, वसु इत्युक्ते किम्? ऐश्वर्यं। वसु च इति तद् एण्ड् इति भवति। वसु आहरामः। वसु किं भवति वने? प्राणिनां चर्म, मयूरस्य पिच्छा अथवा वृक्षाणां शाखाः, एवं बहुविधानि वने वन्यवस्तूनि यानि भवन्ति तदेव तेषाम् ऐश्वर्यं। तद्विक्रीयते, धनं सम्पादयन्ति, मांसादिकमपि भवति तत्र। अतः वने चरामः, वसु च आहरामः, नदीः तरामः। किं वने जीवनं सुलभं भवति वा? न, मध्ये कण्टकानि बहूनि भवन्ति। नदी प्रवहति, पर्वतमपि भवति, अथवा मार्गः कठिनः भवति। नदीः तरामः, ते नदी अस्ति चेत् तत् तीर्त्वा अन्य पारं गच्छन्ति, अन्य तटं गच्छन्ति, तत्रापि भ्रमन्ति, वस्तूनि स्वीकुर्वन्ति। एवं नदीः तरामः, न भयं स्मरामः। तेषां भयम् इति पदं ते न जानन्ति, यतः वने अतीव सुखकरवातावरणं न भवति, बहु क्लेशाः भवन्ति एव। अतः तादृशपरिस्थितौ अपि ते अतीव भयरहिताः कार्यं कुर्वन्ति। एतत् सर्वं किरातानाम् अथवा व्याधानां दिनचर्या। वने चरामः, वसु च आहरामः, नदीः तरामः, न भयं स्मरामः। तेषामपि ते सर्वे मुक्तिं गताः रामपदानुषङ्गात्। अनुषङ्गात् इत्युक्ते सम्बन्धात्। राम इति पदस्य सम्बन्धेन एव ते सर्वे मुक्तिभाजाः, मुक्तिं प्राप्तवन्तः इति। कथं? केवलं संस्कृतभाषया एतत् शक्यते। ते परस्परं संस्कृतेन एव व्यवहारं कुर्वन्ति स्म। नो चेत् अन्य तमिळ् भाषया, कन्नड भाषा, एतादृशपदानि रामः कुत्र आगच्छति? तत्र वयं गच्छामः इति वदामि चेदपि तत्र न आगच्छति। अन्य भाषायां तु रामः तत्र न आगच्छति एव। ते सर्वे संस्कृतं व्यावहारिकभाषा आसीत् इति कवेः एतद् सत्यं वयं सर्वे जानीमः। नो चेत् किमर्थं कोटिशः ग्रन्थाः संस्कृतभाषया विरचिताः, काव्यानि, नाटकानि। तत्रापि नाटकं तु केवलं मनोरञ्जनार्थं क्रियते। इदानीम् एकः चलच्चित्रं निर्दिश्य तस्य प्रकाशनं भवति चेत् जनसामान्यभाषायाम् एव भवति तत्। तदानीमपि यदि संस्कृतं व्यावहारिकभाषा नासीत्, तदा किमर्थं कवयः संस्कृतभाषया नाटकानि रचयन्ति स्म? तत्तु सामान्यजनानां मनोरञ्जनार्थं नाटकानि भवन्ति। अतः एतेन एव संस्कृतभाषा व्यावहारिकी भाषा आसीत् इति तत्तु स्पष्टं भवति। तत् प्रायः कविः वक्तुम् इच्छति। तस्य रामनाम अपि तत्र तस्य सम्बन्धमपि कल्पयित्वा सुन्दरश्लोकमिदं रामनाम्नः महिमा भवति, संस्कृतस्य विषये अपि भवति। अतः अद्य संस्कृतभाषायाः संस्कृतवाङ्मयस्य परिचयं प्राप्य अनन्तरं मन्दं मन्दं गद्यस्य तु भवति एव। अतः आरम्भिकस्तरे तत्र सागरवत् अस्ति संस्कृतवाङ्मयम्। अस्माकं मनसि इदानीं कथम् एतत् सर्वं पठितुं शक्यते मया इति भीतिः मास्तु। यतः अनन्तपारं किल शब्दशास्त्रम्, अल्पश्च आयुः, बहवश्च विघ्नाः, सारं ततो ग्राह्यमपास्य फल्गु, हंसैर्यथा क्षीरमिवाम्बुमध्यात् इति अस्ति। संस्कृतवाङ्मयं सागरवत् अस्ति। किम् अस्माभिः सर्वं पठितुं शक्यते वा? न। अस्माकं धीशक्तिः, अस्माकं योग्यतानुगुणं वयं पठितुं शक्नुमः। तन्मध्येपि बहवः विघ्नाः भवन्ति। एतद् महान् सागरः
तन्मध्ये यद्यपि अस्माकं मनसि आशा अस्ति, बहु विघ्नाः भवन्ति। तदा किं करणीयं? सुभाषितकारः एव उपायमपि सूचयति। सारभूतं यदस्ति तत् स्वीकुर्मः। हंसपक्षी संस्कृतकाव्येषु तस्य नीरक्षीरविवेकः बहुधा श्रूयते। तथा हंसपक्षिणः, हंसज्ञानप्रतीकः, सरस्वत्याः वाहनं हंसः, ब्रह्मा हंसवाहनः। एवं हंसपक्षिवत् वयमपि यत् सारभूतम् अस्ति तत् स्वीकुर्मः। यत् सारम् अस्ति, सारं यदा, सारं तु सर्वे जानीमः, तत् बहु इच्छन्ति, रसम् इति भवति, तद् सर्वं सारं सम्भूय तद् भवति। तथा सारभूतं साहित्यम् एकैकम् एवमेव क्रमशः पठामः, अनन्तरम् आनन्दं, नित्यानन्दम् अनुभवामः। अद्य प्रथमं संस्कृतसाहित्यस्य परिचयं प्राप्नुमः। अद्य अस्तु, एतत् केवलं सिंहावलोकनम्। सिंहावलोकनम् इत्युक्ते किम्? सर्वम् एतदेव बहुधा विभागः कृतः। अहं केवलं भवतां पुरतः एतस्य चित्रणं ददामि, कथं संस्कृतवाङ्मयस्य विभागः कृतः, अस्माकं वयं कुत्र स्मः इति। गद्यकाव्यं वयं पठामः, यतः बहूनां मनसि किं वेदः, वेदविषये, उपनिषदः विषये तेषां परिचयः अस्ति। एवमेव क्रमेण संस्कृतवाङ्मयस्य विविधस्तराणां परिचयम् अद्य प्राप्नुमः। संस्कृतवाङ्मयं द्विधा, वैदिकसाहित्यं, लौकिकसाहित्यम् इति प्रधानतया द्विधा विभक्तुं शक्यते। वैदिकसाहित्यविषये अधिकम् अहं न वदामि, यतः तद् बहु विस्तरेण तद् गच्छति। केवलं तत्र वैदिकसाहित्ये किं किम् अस्ति, संस्कृतम् इति पदं श्रुत्वा एव केचन अहं वेदं पठितुम् इच्छामि, अहं किञ्चित् पठितवान्, एवमेवं वदन्ति। किन्तु वेदस्य तादृश सौलभ्यं नास्ति, सर्वेषाम् अधिकारः नास्ति। वदामि, वेदस्य, वैदिकसाहित्यस्य विभागद्वयम् अस्ति, श्रुतिः, स्मृतिः। श्रुतिः यद् श्रवणेन, मौखिकपरम्परा, that which they are the revelations of the great sages, अतः एव तेषाम् अपौरुषेयः इति नाम अस्ति। They are heard, the knowledge, the vast heap अथवा ज्ञानराशिः, ज्ञानभण्डारं, स एव वेदः। श्रुतिः इति तस्य नाम। अनन्तरं स्मृतिः, that are to be remembered, तस्य नाम स्मृतिः इति। स्मरणेन वेदसारः यदनुभूयते सः स्मृतिः भवति। अत्र वेदेषु 4 वेदाः भवन्तः जानन्ति एव। वेदे अपि संहिताः, ब्राह्मणाः, आरण्यकानि, उपनिषदः। अत्र वेदान्तः इत्यपि नाम अस्ति। प्रथमभागद्वयं संहिताः, ब्राह्मणाः, अत्र मन्त्रात्मकम्, अत्र गद्यविवरणात्मकम्। अस्माकं गद्यस्य for all source of literature, Vedic literature is the base. स एव यदा तत् मूलशिला भवति, तथा भारतीय वाङ्मयस्य अथवा ज्ञानपरम्परायाः मूलं वेदाः एव। तत्र संहिता, ब्राह्मणाः कर्मकाण्डत्वेन तेषां प्रसिद्धिः, तयोः प्रसिद्धिः। आरण्यकानि, उपनिषदः, एतौ ज्ञानकाण्डत्वेन एतयोः प्रसिद्धिः। अनन्तरं वेदाङ्गानि, वेदानाम् अध्ययनार्थं 6 अङ्गानि सन्ति। शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं, कल्प इति वेदाङ्गानि सन्ति। उपाङ्गानि, उपवेद इत्यपि अस्ति एतस्य। धनुर्वेद, आयुर्वेद, गान्धर्ववेद, अनन्तरं केचन अर्थशास्त्रम् इति वदति, केचन
स्थापत्यवेद शिल्पशास्त्रस्य सम्बन्धि तदपि वदन्ति। धर्मशास्त्राणि तत्र स्मृतयः मनुस्मृति याज्ञवल्क्यस्मृति पराशरस्मृति एवं 18 कदाचित् 19 अपि सन्ति। पुराणानि व्यासमहर्षिणा एव रचितानि इति प्रसिद्धानि मद्वयं व्रत्रयम् एवं सन्ति। 18 पुराणानि सन्ति। अनन्तरम् इतिहास रामायणं महाभारतम् इतिहासरूपेण अस्ति। नीतिशास्त्राणि कामन्दकी नीतिशास्त्रं दण्डनीति ब्रह्मा इति ब्रह्मणः वा ब्रह्मा इति अस्ति नीतिशास्त्रम् इति दण्डनीतिः इति तदपि वैदिक वेदस्य साराः एव भिन्नभिन्नतया भिन्नप्रकारेण प्रकाशिताः। अनन्तरं दर्शनग्रन्थाः तत्र अध्यात्मविद्यायाः 6 दर्शनानि इति प्रसिद्धानि तेषां दर्शनग्रन्थाः 6 सन्ति। एवम् एतत् सर्वम् आहत्य वैदिकसाहित्यं भवति। अत्रापि पुनः किं मीमांसा धर्म अत्र 6 भागाः सन्ति। उत्तरमीमांसा पूर्वमीमांसा वैशेषिक न्याय एवं सर्वं बहु तत्र तदेव बृहत् अस्ति वैदिकसाहित्यं। प्रधानतया अत्र श्रुतिकालः यदस्ति अथवा श्रुतयः ये सन्ति तेषां प्रभुसंहिता इति वक्तुं वदन्ति। प्रभुः इत्युक्ते राजा, प्रभुसंहिता राजाज्ञा सुग्रीवाज्ञा इति वदामः। किं तस्य अर्थः? तत्र अस्माकं किमपि अहं करोमि वा न वा इति विकल्पः नास्ति, आप्शन् नास्ति। करणीयम् एव, सत्यं वद, धर्मं चर। अत्र यद् उच्यते तत् करणीयम् एव, अस्माकं कर्तव्यं तथा अस्ति। सः वेदानां प्रभुसंहिता इति प्रसिद्धिः अस्ति। अनन्तरम् एतेषाम् इतिहासपुराणानां मित्रसंहिता अथवा सुहृत्संहिता इति प्रसिद्धिः। मित्रं किं करोति? एवं एषः उत्तममार्गः उत्तमकार्यम्, एषः अकार्यम् अथवा पापं न करणीयं, मार्गम् उभयमपि दर्शयित्वा एतत् करोति चेत् उत्तम फलं लभते, एतत् अकार्यम् अथवा पापं करोति चेत् तस्य फलं लभते इति केवलं मार्गं निर्दिशति, किन्तु अन्तिमः चयनं द फाइनल चॉइस इज अवर्स तथा भवति। सुहृत् संहिता इति भवति। अनन्तरम् अत्र पश्यामः लौकिकसाहित्यम्। एतत् अत्र परा अपरा विद्या एवं बहुविधप्रकारेण भवति विभागः। अहं पूर्वमपि उक्तवती, केवलं सूक्ष्मरूपेण क्षम्यतां स्थूलरूपेण एतद् वदन्ती अस्मि। इदानीं द्वितीयविभागं पश्यामः, लौकिकसाहित्यम्। अत्र किं भवति? प्रधानतया श्रव्यकाव्यं दृश्यकाव्यं। प्रायः रूपकपाठनसमये अहम् उक्तवती, दृश्यकाव्ये 10 विधरूपकाणि सन्ति, नाटकम् अपि एकं विधं। तत्र रूपकम् इत्येव तेषां नाम, यतः अभिनयेन रूप्यते, तत्र अभिनयः एव प्रधानः। तत्र विविधलक्षणानि सन्ति। धनञ्जयः इति 10 रूपकम् इत्येव रचितवान् अस्ति, भरतस्य नाट्यशास्त्रम् आधारीकृत्य। तत्र 10 विधानि सन्ति। अस्माकं लक्ष्यं तु अत्र श्रव्यकाव्यं। श्रव्यकाव्यं 3 विधम् अस्ति, पद्यं गद्यं चम्पूः। अत्र पद्यं प्रायः यत्र छन्दोबद्ध 4 पादाः भवन्ति, each line is called as a pada, यत् छन्दो नियमान् अनुसृत्य यस्य रचना भवति तत् पद्यम् इति भवति। अनन्तरं गद्यं किञ्चित् विवरणात्मकं, तत्र पादरहितः साहित्यं भवति। पद्यस्य बहूनि उदाहरणानि महाकाव्यानि
खण्डकाव्यानि अत्र रामायणं महाभारतं सर्वं पद्यरूपेण एव अस्ति। अनन्तरं रघुवंश बहूनां कवीनां काव्यानि पद्यरूपेण एव अस्ति। गद्ये प्रसिद्धं बाणस्य कादम्बरी वयं जानीमः। प्रायः दर्शनग्रन्थाः अपि द फिलासफिकल् वर्क्स् ते अपि गद्यरूपेण एव बहुधा दृश्यन्ते। तेषां तत्र यतः विवरणात्मकविषयः यदा भवति तत्र दर्शनग्रन्थाः अपि गद्यरूपेण सन्ति। चम्पूः यत्र गद्यपद्ययोः मिश्रणं भवति। भोजस्य रामायणचम्पू अस्ति, नळचम्पू इति प्रसिद्धमस्ति। अनन्तरं नीलकण्ठदीक्षितस्य नीलकण्ठविजयचम्पू इति चम्पूग्रन्थाः अपि सन्ति। गद्यम् इति एकः प्रकारः अत्र दृश्यते। संस्कृतवाङ्मये वैदिकसाहित्यं, लौकिकसाहित्यम् एतत् सर्वम् इतिहासपुराणानां पुराण किमपि अस्ति तत्र वदामि। वेदः वदति यदा अल्पश्रुतात् वेदो बिभेति इति। किमपि न ज्ञात्वा वेदं पठितुम् एषः आगतवान् किम् अनर्थं करोति इति सः वेदपुरुषः बहु चिन्तितः भवति इति एकः श्लोकः अस्ति। वेदस्य सारः एव श्रीमद् रामायणे अस्ति। रामायणे महाभारते वेदः इत्युक्ते केवलं मन्त्रात्मक एतद् न, तत्र लौकिक उपयोगार्थमपि अस्ति, किन्तु सर्वे वेदं पठितुम् अधिकारिणः न सन्ति। एतस्मात् कारणात् भिन्न भिन्न प्रकारेण ग्रन्थाः यत् सामान्य जनानामपि वेदसारः यत् दैनन्दिन जीवने यत् कर्तुं शक्यते तदर्थं भिन्न भिन्न स्तरे भिन्न भिन्न रचनाः प्रवृत्ताः। अतः गद्यं लौकिकसाहित्ये अस्ति। एतत् श्रव्य काव्यस्य एकः विभागः। एतत् ज्ञात्वा इदानीं केवलं रामायणविषये के कवयः किं रचितवन्तः इति किञ्चित् वक्तुम् इच्छामि। यतः रामायणम् आदिकाव्यम् इति प्रसिद्धम्। आदिकाव्यम् इति किमर्थम् एतस्य नाम? अहम् उक्तवती, शोकः श्लोकत्वम् आगतः। वाल्मीकि महर्षिः सः नारदं पृच्छति, अस्मिन् लोके कोऽपि कोन् तपस्वी वाग्विदामरं कोन्वस्ति साम्प्रतं लोके गुणवान् कश्च वीर्यवान् इति एवं सः बहु प्रश्नान् करोति। एतादृशपुरुषः कोऽपि अस्ति वा लोके इति नारद महर्षिं पृच्छति। तदा महर्षिः तं रामस्य कथां श्रावयति। तत् श्रुत्वा एषः अनन्तरं नारदः प्रतिगच्छति। एषः तमसा नदीतीरे वाल्मीकि महर्षिः स्नानार्थं गच्छति। तत्र तमसा नदी अतीव कल्मषरहिता अकर्दममिदं तीर्थं सन्मनुष्य मनो यथा इति वदति। तस्य वाल्मीकि रामायणस्य शैली अतीव रुचिरा अस्ति। तस्य सुकुमारशैली, वैदर्भी शैली इति। अनन्तरं यदा लक्षणग्रन्थाः भवन्ति तदा तस्याः शैली एवम् इति वदन्ति। अतीव सुन्दर उपमा अलङ्कारवाक्यानि। सन्मनुष्य मनो यथा इति वाल्मीकि महर्षि तमसा नद्याः जलं वर्णयति। तत्र सर्वत्र प्रशान्तवातावरणं यदा अस्ति तत्र एकस्याः शाखायाः उपरि पक्षिद्वयं तत्र किमपि तेषां भाषया किमपि परस्परं व्यवहरतः तदा व्याधः निषादः एकं मारयति बाणेन। पक्षी हतः अधः पतति। एषा अन्या पक्षी या आसीत् सा अतीव क्रन्दति, आक्रन्दनं करोति। एतत् सर्वं दृष्ट्वा दुःखेन वाल्मीकि महर्षिणा एकः श्लोकः, मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत् क्रौञ्चमिथुनादेकम् अवधीः काममोहितम् इति सः वदति।
तत् शापः इति केचन वदन्ति, विषादेन तस्य मुखात् निर्गतानि पदानि इति वदन्ति। तत् किमपि मा निषाद इति श्लोकम् अधिकृत्य एव बहु विस्तरेण व्याख्यानं कुर्वन्ति पण्डिताः। अस्तु, तस्य एव आश्चर्यं भवति। कदाचित् वयं किमपि कार्यं कुर्मः, अनन्तरं कानिचन दिनानाम् अनन्तरं अहमेव कृतवती वा, मया एव एतत् सर्वम्, एतत् महत् कार्यं मया कृतं वा इति आश्चर्यम् अनुभूयते। तथैव महर्षेः अपि सः स्नानं सन्ध्यादिकं सर्वं कृत्वा आश्रमं प्रत्यागच्छति। शिष्याः अपि भरद्वाजादयः तस्य शिष्याः तेन सह आगच्छन्ति। तेषामपि आश्चर्यं, ते पुनः पुनः तदेव वदन्ति। तेषां मनसि अपि कथम् अस्माकं महर्षेः मुखात् एवं छन्दोबद्धरूपेण एवं कथम् एतद् आगतं निर्गतम् इति ते। अनन्तरं तस्य कारणं ब्रह्मा वदति, शोकः, महर्षेः शोकः श्लोकत्वम् आगतः। शोकः, even there the beauty of this language, you please experience, you can experience. शोकः श्लोकत्वम् आगतः। कोऽपि सुभाषितकारः एतदेव हास्यरूपेण वदति। यत्र तिष्ठ शोकः श्लोकः श्लोकत्वं श्लोकः यत्र तिष्ठन्ति पण्डिताः, लकारो लुप्यते तत्र यत्र तिष्ठन्त्यपण्डिताः। श्लोकः श्लोकत्वम् आयाति यत्र तिष्ठन्ति पण्डिताः। लकारो लुप्यते तत्र यत्र तिष्ठन्त्यपण्डिताः, तत्र सन्धिः अस्ति। यत्र पण्डिताः तिष्ठन्ति, श्लोकः श्लोकत्वं, श्लोकत्वेन, श्लोकः यथा श्लोकः अस्ति तस्य सर्व चमत्कारेण अर्थानुसारेण अनुभूयते। इत्युक्ते तस्य तत्त्वं, the essence of a shloka is admired as a shloka yatra panditaah tishtanti. Lakaro lupyate tatra, just that lakara disappears. Shloka, even in English, if you see SHLOKA, we write like this, that L, the letter L disappears. What remains is shoka. Yatra tishtanti apanditaah, tishtanti apanditaah, yatra Ajnaninaha, Vivekarahitaha, those who cannot interpret. It doesn't talk about whom do we call as foolish. It is not just ignorance. It is the lack of proper knowledge. Vivekaha yada nasti, tatra kevalam shokaha eva bhavati. Lakaro lupyate yad tatra yatra tishthantyapanditaha. Ataha वाल्मीकि मुनेः शोकः अत्र श्लोकत्वम् आगतः। अनन्तरं ब्रह्मा वदति, न तत्र कारणमस्ति, भवान् रामायण काव्यं रचयतु इति। अतः एव सः आदिकविः इति प्रसिद्धः। तस्य काव्यं प्रथम लौकिकसाहित्ये प्रथम छन्दोबद्धकाव्यं, यत् अनुष्टुप् छन्दसा रचितम्। अतः एव तस्य आदिकाव्यम् इति प्रसिद्धिः। अनन्तरं प्रादेशिकभाषासु कन्नडभाषायाम् आदिकविः पम्पः अथवा तमिळ् भाषायां कोऽपि अस्ति, तथा भवति। किन्तु प्रथम आदिकविः इत्युक्ते वाल्मीकेः एव तत्र एतत् करणीयम्। आदिकाव्यं श्रीमद् रामायणम् एव। अनन्तरं वयं भासस्य प्रतिमानाटकम्, अभिषेकनाटकम्, एतत् रामायणेन आधारीकृतम्। रामायण महाभारते उपजीव्य काव्यत्वेन प्रसिद्धिं प्राप्नुता। उपजीव्य काव्यम् इत्युक्ते एतस्य आधारेण अथवा एतयोः आधारेण बहूनि अन्ये अनन्तरं ये कवयः आगताः, तेषां सर्वेषां the main source of their work is either Ramayana or Mahabharata. Sometimes even Bhagavata can be included. It can be 3 or 2. Usually, Itihasa means we say only Ramayana and Mahabharata.
एतेन आधारेण एव अनन्तरं ये कवयः आगताः ते सर्वे तेषां काव्यग्रथने रामायणस्य सारः अथवा महाभारतस्य विषये भासस्य प्रतिमानाटकम् अभिषेकनाटकम् इति अस्ति। कालिदासस्य रघुवंशम् अतीव प्रसिद्धम्। अनन्त कालिदासस्य कालः प्रायः प्रथम अथवा चतुर्थ दशकम् इति चिन्तयामः चेत्, अनन्तरं पञ्चमशताब्दे भट्टी इति कविः रावणवधम् इति, सः ग्रन्थः तु वैयाकरणानाम् अतीव उपयुक्तग्रन्थः। तत्र व्याकरणमपि अस्ति, अति क्लिष्ट व्याकरणं रावणवधकथाद्वारा सः लिखितवान् अस्ति इति ज्ञायते। अनन्तरं षष्ठशतके कुमारदासः इति, सः सिंहलदेशस्य कविः इति श्रूयते, सः जानकीहरणम् इति लिखितवान्। अनन्तरं दशके अभिनन्दः इति रामचरितं, पुनः दशमशतके क्षेमेन्द्रः रामायणमञ्जरी। अनन्तरं त्रयोदशशतके मध्ये मध्ये अन्ये ग्रन्थाः अपि सन्ति। प्रधानतया अहं परिचयं वदामि। वेदान्तदेशिकानां रघुवीरगद्यम्, अनन्तरं हंससन्देशः, तत्रापि रामस्य कथा एव। वेदान्तदेशिकः कवि कालिदासेन अत्यन्तं प्रेरिताः प्रभाविताः। यथा तत्र मेघसन्देशः अस्ति, रामायण कथावस्तुम् आधारीकृत्य हंससन्देशः इत्यपि सन्देशकाव्यम् अथवा गीतिकाव्यम् इति वक्तुं शक्यते। अनन्तरं कविराजसूरी इति राघवपाण्डवीयम् इति, सः 12 दशके आसीत्। हरदत्तसूरी इति राघवनैषधीयम् इति लिखितवान्। अनन्तरं सीता स्वयंवरकाव्यम्, आन्ध्ररामायणम् अस्ति, कम्बरामायणम् अस्ति। अनन्तरं चम्पू ग्रन्थाः, भोजचम्पू अथवा भोजराजस्य चम्पू रामायणम् इति प्रसिद्धम्। अनन्तरं भवभूतिः इति कविः, तस्य उत्तररामचरितम् अथवा महावीरचरितं, सः अपि तस्य नामद्वयम् अस्ति, उत्तररामचरितम् अथवा महावीरचरितम् इति अस्ति। मुरारिः इति अनर्घराघवं, सः बालवाल्मीकिः इत्येव प्रसिद्धः आसीत्, सः रचितवान् अस्ति। अन्यान्य प्रादेशिकभाषासु तेलुगु भाषायाम् अस्ति आन्ध्ररामायणम् इति अस्ति, तमिळ् भाषाया कम्बरामायणम् इति अस्ति, कन्नडे नरहरिकवेः तोरवे रामायण इति अस्ति। एवं राघवाभ्युदयकाव्यम् इति अस्ति, जयदेवस्य प्रसन्नराघव, आश्चर्यचूडामणिः, एवं बहुविधग्रन्थाः रचिताः। अनन्तरकालीनाः दाससाहित्ये अपि तेषां गीतद्वारा इदानीं वाग्गेयकाराः इति वदामः, त्यागराजानां रामभक्तिं वयं सर्वे सङ्गीतद्वारा तस्य रसास्वादं कर्तुं शक्नुमः। रामायणम् आधारीकृत्य बहु इत्युक्ते केवलं ये ग्रन्थाः प्राप्ताः तेषां विषये वदन्ति अस्मि, कति लुप्ताः कोऽपि न जानाति। पञ्चशताधिकाः ग्रन्थाः रामायणम् अधिकृत्य एव रचिताः। तादृशं रामायणं गद्यरूपेण वयमपि आस्वादयामः। अग्रिम अवधौ श्री वेदान्तदेशिकानां परिचयं कारयित्वा अनन्तरं गच्छामि। अद्य अत्रैव समापयामः शान्तिमन्त्रेण सह। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। धन्यवादाः। शुभरात्रिः।